नवदशैष्या क्रीडासु भारतस्य प्रदर्शनम् ऐतिहासिकमासीत्। भारतेन एशिया क्रीडानाम् इतिहासे प्रथमवारं शताधिक पदकानि तु समर्जितानि एव, सममेव भारतस्य अनेकानि पदकानि अपि ऐतिहासिकानि आसन्। एथलेटिक्स, लक्ष्यभेद, धनुर्वेद इत्यादि स्पर्धासु भारतेन नूतन कीर्तिमानाङ्कं सृष्टम्। नवदशैषा क्रीडासु भारतस्य प्रदर्शनं पश्यामः चेत् भारतेन एथलेटिक्स श्रेण्यां सर्वाधिकानि 39 पदकानि समर्जितानि, यस्मिन् 6 स्वर्णपदकानि, 14 रजतपदकानि, 9 कांस्यपदकानि सम्मिलितानि सन्ति। तत्रैव लक्ष्यभेदस्पर्धायां भारतं 22 पदकानि स्वीयाङ्के कृतवान्। अस्मिन् 7 स्वर्णानि, 9 रजतानि, 6 कांस्यपदकानि सन्ति। लक्ष्यभेदस्पर्धायाम् आहत्य 9 पदकानि जितानि, यस्मिन् सन्ति 5 स्वर्णपदकानि, 2 रजतपदके, 2 च कांस्यपदके। भारतेन नवदशैषा क्रीडासु स्वीयम् अधुना यावत् संख्यायां विशालतमम् अर्थात् 55+600 क्रीडकानां दलं प्रेषितम्। एतासु क्रीडासु क्रीडकैः प्राक्तनकीर्तिमानादीनि ध्वस्तप्रयाणि कृतानि। एथलेटिक्स श्रेण्यां भारतम् एशिया क्रीडासु अद्य यावत् स्वकीयम् उत्कृष्टतमं प्रदर्शनं कुर्वत् सर्वाधिकपदकानि समर्जितवत्। धनुर्वेदस्पर्धायां भारतेन 5 स्वर्णपदकानि समेत्य 9 पदकानि विजित्य इतिहासः रचितः। बैडमिंटन स्पर्धायामपि भारतस्य ऐतिहासिकप्रदर्शनं अवलोकितं गतम्। भारतस्य पुरुषदलेन रजतपदकं विजितम्। तत्रैव HS प्रणोय इत्यनेन 41 वर्षाणाम् अनन्तरं भारताय पुरुषैकलवर्गे पदकं समर्जितवत्। तत्रैव चिराग शेट्टी सात्विक साईराज इत्यनयोः युगलेन पुरुषयुगलवर्गे ऐतिहासिकस्वर्णपदकं विजित्य इतिहासः रचितः। ब्रिज इत्यस्यां क्रीडायामपि भारतीयक्रीडकाः एशिया क्रीडायाः इतिहासे 3rd पदकं जितवन्तः। सेपक टेक्रॉ इत्यस्यां क्रीडायामपि भारताय महिलाश्रेण्याम् ऐतिहासिकं पदकं प्राप्तम्। स्क्वाश क्रीडायां सौरभ घोषालः अनवरतं 5 पदकानि विजित्य आदिक्रीडकः अभवत्। कैनो स्पर्धायामपि भारतेन एशिया क्रीडायाः इतिहासे स्वीय 2nd जितम्। टेबल टेनिस इति स्पर्धायां भारतं महिलायुगले प्रप्रथमं एशिया क्रीडासु पदकं जितवत्। गोल्फ क्रीडायां अदितिः एशिया क्रीडासु पदकं विजित्य प्रथमा भारतीया महिला गोल्फ क्रीडिका अभवत्। अश्वारोहण धावन स्पर्धायामपि भारतं 42 वर्षाणि अनन्तरं पदकं विजितवत्। आहत्य वक्तुं शक्नुमः यत् नवदशैष्या क्रीडाः भारतीय क्रीडायाः इतिहासे विशिष्टोपलब्धिरूपेण समक्षमागताः। नूनं भारतीयदलेन 100 मानं पूरयित्वा अधुना भारतं खेलानां महाशक्तिरूपेण स्थापितमस्ति। वार्तावली वृत्तम् DD News।